हरिओं टू आल द डिवैन वेलकम टू टूडे गीता योग सेशन नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः परब्रह्म तस्मै श्रीगुरवे नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः Om Shreem Hreem Saraswat Namaha Hari Tatsat Shri Guru Namaha Hari Om and welcome to another session of Gita Yoga. Today we will be practicing 27, 28, and 29. As usual, uh, please repeat after you hear Padmaji's voice. नी क्वेश्चन प्लीज स्टेडर श्वशुरा शशुराहृदेन

अवस्थितान् श्वशुरान् सुहृदश्चैव श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः

सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः ಸರ್ವಾನ್ ಬಂಧು ನವಸ್ಥಿತಾನ್ ಫಾದರ್ಸ್ ಇನ್-ಲಾ ಮತ್ತು ವೆಲ್-ವಿಷರ್ಸ್ ಸೀಂಗ್ ಆಲ್ his ರಿಲೇಟಿವ್ಸ್ ಪ್ರೆಸೆಂಟ್ देयर ಅಲ್ಲಿ ಅವರ ಮಾವ ಮತ್ತು ಹಿತೈಷಿಗಳು ಎಲ್ಲಾ ಸಂಬಂಧಿಕರನ್ನು ನೋಡಿ अर्जुन अर्जुन उवाच उवाच कृपया कृपया परयह परयह अविष्टह अविष्टह विशीदम विशीदम इदम इदम अब्रवीत अब्रवीत दृष्ट्वा दृष्ट्वा इमम इमम स्व स्व जनं जनं कृष्ण कृष्ण युयुत्सुयुत्सुं अर्जुन उवाच अर्जुन उवाच कृपया परया विष्टो कृपया परया विष्टो निदमब्रवीत् विषीदन् निदमब्रवीत् दृष्ट्वे मम स्वजनं कृष्ण दृष्ट्वे मं स्वजनं कृष्ण युयुत्सुं समुपस्थितम् युयुत्सुं समुपस्थितम् अर्जुन उवाच अर्जुन उवाच कृपया परयाविष्टो निदमब्रवीत् दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितम् दृष्ट्वे स्वजनं कृष्ण युयुत्सुं समुपस्थितम् अर्जुन उवाच कृपया परयाविष्टो विष्टो विषीदन्निदमब्रवीत् दृष्ट्वे मं स्वजनं कृष्ण युयुत्सुं समुपस्थितम् अर्जुन उवाच कृपया परया विष्टो विषीदनिदमब्रवीत् दृष्ट्वे मम स्वजनम् कृष्ण युयोत्सुम् समुपस्थितम् अर्जुन ओवरवेल्म्ड विथ कंपैशन एंड विथ डीप सॉरो स्पोक द फॉलोइंग वर्ड्स ओ कृष्णा ಮೈ ಓನ್ ಕಿಂಗ್ಸ್ಮೆನ್ ಅರ್ಜುನನು ಸಹಾನುಭೂತಿಯಿಂದ ಮತ್ತು ಆಳವಾದ ದುಃಖದಿಂದ ಈ ಕೆಳಗಿನ ಮಾತುಗಳನ್ನು ಹೇಳಿದನು ಓ ಕೃಷ್ಣ ಇಲ್ಲಿ ಯುದ್ಧಕ್ಕೆ ಒಬ್ಬರನ್ನೊಬ್ಬರು ಕೊಲ್ಲುವ ಉದ್ದೇಶದಿಂದ ಸಜ್ಜುಗೊಂಡಿರುವ ನನ್ನ ಸ್ವಂತ ಬಂಧುಗಳನ್ನು ನೋಡಿ सी दंती सी दंती मम मम गात्राणि गात्राणि मुखम मुखम च च परिशुष्यति परिशुष्यति वेपथुहु वेपथुहु च च शरीरे शरीरे में मे रोम रोम हर्षः हर्षः च जायते जायते सीदन्ति मम गात्राणि सीदन्ति मम गात्राणि मुखं च परिशुष्यति मुखं च परिशुष्यति वेपथुश्च शरीरे मे वेपथुश्च शरीरे मे रोमहर्षश्च जायते।, रो जायते सीदन्ति मम गात्राणि मुखं च परिशुष्यति सीदन्ति मम गात्राणि परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते वेपथुश्च शरीरे मे रोमहर्षश्च जायते सीदन्ति मम गात्राणि मुखं च परिशुष्यति शरीरे मे रोमहर्षश्च सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्चे रोमहर्षश्चिम् आर् वीकनिङ्ग् एण्ड् मै मौत् इस् अप् ಮೈ ಹೋಲ್ ಬಾಡಿ ಶಡರ್ಸ್ ಮೈ ಹೇರ್ ನನ್ನ ಕೈಕಾಲುಗಳು ದುರ್ಬಲಗೊಳ್ಳುತ್ತಿವೆ ಮತ್ತು ನನ್ನ ಬಾಯಿ ಒಣಗುತ್ತಿದೆ ನನ್ನ ಇಡೀ ದೇಹ ನಡುಗುತ್ತಿದೆ ನನ್ನ ಕೂದಲು ತುದಿಯಲ್ಲಿ ನಿಂತಿವೆ मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय ॐ शान्ति शान्तिशान्तिः मूकं करोति वाचालम् पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु हरि ओम तत्सत श्री गुरुभ्यो नमः सर्व श्री कृष्णार्पणमस्तु थैंक यू फॉर जॉइनिंग टुडे थैंक यू ऑल हरि ओम हरि ओम थैंक यू फॉर हरि ओम हरि ओम हरि ओम हरि ओम विजय थैंक यू वेरी मच हरि ओम हरि ओम हरि ओम